देवी सूक्तम्। श्री गुरुभ्यो नमः। हरि ओम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। ॐ अहं रुद्रेभिर्वसुभिश्चराम् अहमादित्यैरुदविश्वदेवै अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमस्विनो अहं सोममाहनसं विवर्म्यहं त्वष्टारमुदभूषणं भगम् अहं ददामि द्रविणं हविष्मदे सुप्राव्ये यजमानाय सुन्वते। अहं राष्ट्री सङ्गमने वसूनां चिकित्सी प्रथमा यज्ञानां तां मां देवा व्यदतु पुरुद्रा भूरिस्ताद्रां भूर्यां वेशयन्ति। मया सो अन्नमत्ति यो विपश्यति यप्राणीति ययीं शृणोत्युक्तम् अमन्तवोमान्त उपक्षियन्ति श्रुतिश्रुतस्रद्विवन्दे वदामि। अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुदमानुषेऽपि यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं शिन्तं सुमेधाम्। अहं रुद्राय तनुरातनोमि ब्रह्मद्विषे हन्तबाहु। अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश। अहं सुवे पितरमस्य मोदन्मम योनि अन्तः समुद्रे ततो विदिष्टे भुवनानुविश्वो तां त्यां वर्ष्मणोपसृजामि। अहमेव वातैव प्रवां यारवमाना भुवनानि विश्वा परो दिवा परयेना पृथिव्यै तावती महिना सम्बभूव। ॐ शान्ति शान्ति शान्तिः। हरिः।